नमस्कारः। नमस्कारः। अत्र मम लैपटॉप मध्ये कनेक्ट न भवति। एकनिमेषः। लैपटॉप मध्ये प्रयत्नः क्रियमाणः अस्ति, तत्र किमर्थं नागच्छति? Ну, значит, 6:45. अत्रैव पाठयामि। श्रूयते खलु? श्रूयते, श्रूयते, समीचीनं श्रूयते। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। यं प्रव्रजन्तमनु यं नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। इदानीं चतुर्थः अध्यायः प्रारब्धः। चतुर्थे अध्याये वेदव्यासः किमर्थं श्रीमद्भागवतं चकार इति विषये प्रश्नः तथा उत्तरं दृश्यते। प्रश्नं कुर्वन्ति शौनकप्रभृतयः, उत्तरं वदति सूतपुराणिकः। तत्र प्रथमं शौनकादीनां प्रश्नः वर्तते बहुशः 10 श्लोकेषु। प्रश्नस्य आरम्भः तत्र 10 श्लोकेषु प्रश्नः एव वर्तते। तत्र प्रथमः प्रश्नः भवति, ते तु वदन्ति सूत सूत महाभाग वदनो वदतां वर कथां भागवतीं पुण्यां यामाह भगवान् शुकः। हे महाभागा सूत, हे वदतां वर, भागवतीं पुण्यां कथाम् अस्मान् प्रति वद। भगवान् शुकः यां भागवतीं कथाम् आह तां कथाम् अस्मान् प्रति वद इति भागवतस्य वचनम् अस्माकं जिज्ञासितं वर्तते, शुश्रूषवः वयं स्मः इति शौनकः प्रथमतः आह। तत्र सूत सूत महाभाग, महाभाग इति महाभाग्यशाली इत्यर्थः। भागशब्दस्य भाग्यम् इत्यप्यर्थः एकः अस्ति। अतिशयेन भगः भागः इति। दीर्घोतिशये इति सूत्रात् अतिशयार्थे अत्र भाग इति दीर्घः आगतः। भगशब्दस्य ऐश्वर्यम् अर्थः। अत्र भागशब्दस्यापि परमेश्वर्यम् अर्थः। दीर्घः अतिशयार्थे वर्तते। इदानीं यथा अतिशयार्थे दीर्घः कथं तेन तत् कर्म कृतं, परीक्षा कथं दत्ता इति पृच्छ्यते चेत् केचन उत्तरं ददति, सम्यक् दत्ता परीक्षा इति वदन्ति। इतोपि अत्यन्तं सम्यक् जाता चेत् असम्यक् जाता इति सा इति दीर्घः उच्यते। अत्र सस्य दीर्घः कुतः इति चेत् अतिशयार्थे, अतिशयद्योतनाय तथा सः शीघ्रं गतवान्, सः शीघ्रं गतवान् इति शीति दीर्घः उच्यते चेत् तस्य आधिक्याद्योतनाय दीर्घोतिशये इति इतोपि दीर्घः तत्र आगच्छति। तद्वदत्रापि अतिशयेन भगः वर्तते इति कृत्वा भागः इति प्रयोगः क्रियते। महाभागः नाम महान्
भागः नाम ऐश्वर्यविशेषः यस्मिन् सः महाभागः तत्सम्बुद्धौ महाभाग हे भाग्यशालिन् इत्यर्थः। अयं शब्दः इदानीं तावत् सर्वेषु शब्देषु सर्वेषां नाम्नि प्रयुज्यते। हे महाभाग आगच्छतु। अत्र तस्य नाम सम्यक् न ज्ञायते चेत् यथा इंग्लिश भाषायां XYZ इति चेत् तद्वत् महाभाग इति शब्दः प्रयुज्यते क्वचित्। क्वचित् आधुनिकशब्दानां यदा विभक्तिषु वर्णनं कर्तुं न शक्यते तदा महाभागशब्दः प्रयुज्यते। तद्यथा आधुनिकः इदानीं कृष्ण राम नारायण इत्यादि शब्देषु क्लेशो नास्ति, परन्तु सचिन् इति कश्चन भवति, सचिन् इति तस्य नाम भवति, तस्य सचिनः सचिनौ सचिनाः इत्यादि शब्दाः न सम्यक् भवन्ति। एतदर्थं सचिन् महाभागः इति उच्यते। तदा सचिन् महाभागः सचिन् महाभागौ सचिन् महाभागाः इति भवितुमर्हति। एवं नरेन्द्र मोदी इति अस्ति। नरेन्द्र मोदी इत्यत्र यदि अत्र नरेन्द्र मोदी अस्ति इति नकारान्तशब्दः वक्तव्यो वा अथवा मोदिः मोदी मोदयः इति वक्तव्यं वा इत्यादि संशयः भवति। तदर्थं किं कुर्वन्ति? नरेन्द्र मोदी महाभागः अस्ति, नरेन्द्र मोदी महाभागेन इदम् उक्तम्, एवं महाभागशब्दः पूर्यते चेत् तदा विभक्ति विपरिणामादि क्लेशः न भवति इति लाघवाय भवति महाभागशब्दः। वस्तुतः महाभागशब्दस्य महाभाग्यशालिन् इत्यर्थः। हे भाग्यशालिन् सूता सूता इति द्विवारम् उच्यते। एतस्य सूत इति किमर्थं नाम? यद्यपि सूत इति जातिविशेषः वर्तते, परन्तु ये अयं सूतः न सूतस्य पुत्रः, अयं तावद् वेदव्यासस्य पुत्रः। वेदव्यासस्य रोमाञ्चात् रोमहर्षणः इति अयं जातः अस्ति, रोमाञ्चात्। तर्हि अयं सूतः कथम् इत्युक्ते अत्र ब्राह्मणोस्य मुखमासीत् बाहु राजन्यः कृतः इत्यादि पुरुषसूक्तोक्तक्रमेण भगवतः मुखात् न केवलं चतुर्मुखः जातवान्, सः जायमानः एव ब्राह्मणः जातवान्। तथा च ब्राह्मणजातिरपि भगवतः मुखादि अवयवेभ्यः जायते खलु। तद्वत् सूत इति जातिविशेषः अपि एतस्य वेदव्यासस्य शरीरात् जाता इति तत्र सूतः नाम सूतजातीयः एषः इति एकः परिहारः। द्वितीयपरिहारः अस्ति अयं सूत इति तस्य नाम भगवतः शरीरात् प्रसूतत्वात् सूतः तावदेव। अयं सूतः नाम सूतजातीयः इति नार्थः इत्यपि केचन याचक्षते, परन्तु सर्वत्रापि अयं सूतजातीयः इति पुराणेषु दृश्यते। अतः भगवतः शरीरादेव सूतजातिरपि आविर्भूता इति अस्माभिः अङ्गीकर्तव्यम्। सूत सूत महाभाग वदनो वदतां वर, हे वदतां वर। वदत्सु वरः वदतां वरः। ये वदन्ति नाम प्रवचनकर्तारः सन्ति तेषु अयं वरः श्रेष्ठः, अतः वदतां वरः। तत्सम्बुद्धौ वदतां वर। अत्र वदतां वर इति पदद्वयं नास्ति, वदतां वरः इति एक एव शब्दः। तत्र अलुक् समासः इति अङ्गीक्रियते। वदतां वरः वदतां वरः इति अयं समासः जातः। मुक्तानां परमागतिः इति भवति तद्वत्। रामायाः सीतायाः पतये नमः इति भवति। सीतायाः पतये नमः इत्यत्र सीतायाः पतये इति समासः, सीतापतये इति वत्। अन्यथा तु सीतायाः पत्ये नमः इति भवेत्। अत्र अलुक् समासः इति अङ्गीक्रियते। अलुक् समासः इति वनेचरः, वने चरति इति वनेचरः इति भवति, वनचरः इति न भवति। अयम् अलुक् समासः, तद्वदेशः। वदतां वर कथां भागवतीं पुण्यां यामाह भगवान् शुकः। वद इति उक्तं, किं वद? कथां वद। कां कथां वद? भागवतीं कथां वद। भगवतः सम्बन्धी भागवती अथवा भागवतग्रन्थस्य सम्बन्धिनी भागवती। सा कथा किमर्थं वक्तव्या इति चेत् पुण्यां, सा पुण्यप्रदा, श्रवणमात्रेण पुण्यं प्रददाति। अतः पुण्यप्रदां भागवतीं कथां वद। याम् आह भगवान् शुकः, यां भागवतीं कथां पूज्यः शुकः तत्र नद्याः तीरे परीक्षितराजस्य पुरतः अवदत् तत् वद। आह इति तु लट्लकारः। आह आहतुः आहुः
आत्थ आहतुः ब्रूथ ब्रवीमि ब्रूवः ब्रूमः इति ब्रूञ् व्यक्तायां धातोः लटि आह इति रूपम्। कस्मिन् युगे प्रवृत्तेयं स्थाने वा केन हेतुना कुतः संचोदितः कृष्णः कृतवान् संहितां मुनिः। भागवती कथा कस्मिन् युगे प्रवृत्ता, कलियुगे वा द्वापर युगे वा कलि त्रेता युगे वा कृतयुगे वा, कस्मिन् युगे प्रवृत्ता इयं स्थाने वा केन हेतुना, कस्मिन् स्थाने एषा कथा प्रवृत्ता, देशः कः कालः कः, कुतः संचोदितः कृष्णः केन पुरुषेण संचोदितः सन् अयं वासिष्ठः कृष्णः वेदव्यासः इमां संहितां कृतवान्। इमां भागवतीं संहितां भागवत पुराणं केन संचोदितः सन् प्रेरितः सन् अयं कृष्णः वासिष्ठकृष्णः वेदव्यासः कृतवान् इति प्रश्नत्रयम् अस्मिन् श्लोके अस्ति। कस्मिन् युगे इयं प्रवृत्ता, इयं नाम श्रीमद्भागवती कथा कस्मिन् युगे प्रवृत्ता इत्यस्य उत्तरं दातव्यम्। अपि च कस्मिन् स्थाने वा प्रवृत्ता इति द्वितीयः प्रश्नः। कस्मिन् स्थाने कस्मिन् प्रदेशे एषा कथा प्रवृत्ता इति द्वितीयः। तृतीयः केन हेतुना इयं कथा प्रवृत्ता, केन हेतुना, हेतुः कः, कारणं किम् इति तृतीयः। कुतः कृष्णः कृतवान् संहिता, कृष्णः नाम कृष्णशब्दस्य अनेके अर्थाः सन्ति। तत्र नामकरणकाले वसुदेवस्य देवकीसुतस्यापि कृष्ण इति नामकरणं कृतम्। एवं पराशर सत्यवतीभ्यां यमुनाद्वीपे सञ्जातस्य द्वैपायनस्यापि कृष्ण इति नाम कृतं नामकरणकाले। अतः कृष्णद्वैपायनः इति वेदव्यासस्य नाम वर्तते। अतः अयं कृष्णः। कुतः अयं कृष्णः इति चेत् कर्षति इति कृष्णः। कर्षणं नाम मोक्षाय कर्षति, मोक्षाय कर्षति, आकर्षणं करोति। स्वस्य ज्ञानसाम्राज्येन भागवत त्रयी प्रभृति ज्ञानेन मोक्षाय सर्वान् भक्तान् कर्षति इति कृत्वा अयं कृष्णः भवति। तादृशः कृष्णः मुनिः संहितां भागवतीं संहितां कुतः संचोदितः सन्, केन संचोदितः सन्, प्रेरितः सन् कृतवान् इति। तत्र चत्वारः प्रश्नाः जाताः। सः पञ्चमं प्रश्नं पृच्छति। तस्य पुत्रो महायोगी समदृक् निर्विकल्पकः एकान्तगतिरुन्निद्रः गूढो मूढ इवेयते कथम् आलक्षितः पौरैः सम्प्राप्तः कुरुजाङ्गलम् उन्मत्तमूकबधिरवत् जडवत् विचरन् गजसाह्वये इति प्रश्नः। त्वं किम् आह किम् आत्थ गङ्गायाः तीरे प्रायोपवेशम् उपविष्टवान् परीक्षित। तत्र शुकः समागतवान्। आगत्य च श्रीमद्भागवतीं कथां तत्र आह इति सूतपुराणिकः इदानीम् अवदत्। एषः पृच्छति शौनकः, भोः अयं शुकः वेदव्यासस्य पुत्रः अवधूतलिङ्गः। अवधूतः नाम यं कमपि न सः स्पृशति, यस्य कस्यापि पुरतः न प्रत्यक्षीभवति, सः एकान्तं तिष्ठति, अनेकेषां जनानां मध्ये न सः सरति। तादृशः कथं वा आगतवान् राज्ञः पुरतः, आगत्य च कथं वा भवतां सर्वेषां सन्निधौ भागवतीं कथाम् आह। एषः तथा अनेकेषाम् अरतिर्जनसंसदि इति तस्य नियमः। जनसंसति यत्र भवति तत्र तस्य रतिरेव नास्ति, सः एकान्तप्रियः। तादृशः मूढो गूढ इवेयते। सः कीदृशः? मूढ इव, उन्मत्त इव, बधिरः इव। नाम बधिरो नाम यस्य शब्दः न श्रूयते सः बधिरः। मूकः नाम येन किमपि वक्तुं न शक्यते, यस्य वागिन्द्रियं नष्टं सः मूकः। उन्मत्तो नाम यः वाक्यं किमपि न परिजानाति, केवलम् आत्मतत्त्वं जानाति, सः उन्मत्तः। उन्मत्तः इत्युक्ते मैड नाम यस्य बाह्यज्ञानं किमपि न भवति, तादृशः उन्मत्तः। अयम् उन्मत्तवत् प्रवर्तते, मूकवत् वर्तते, बधिरवद् वर्तते,
तस्य पुत्रः महायोगी, तस्य नाम तस्य वेदव्यासस्य पुत्रः महायोगी, सः महायोगी वर्तते, यतः अन्तरेव भगवन्तं पश्यति, अतः योगशीलः। अपि च समदृक्, समदृक् नाम सर्वं समं पश्यति, सर्वत्रापि परमात्मा अन्तर्यामी वर्तते इत्यतः सः यथा ज्येष्ठं पश्यति तथा बालमपि पश्यति। बालज्येष्ठयोः व्यत्यासः एव नास्ति। सः कदाचित् बालान् प्रत्यपि नमस्कारं करोति, ज्येष्ठान् यथा तथा। यथा ज्येष्ठाः वृद्धाः भगवतः सन्निधानपात्राः, तथा शिशवः अपि भगवतः सन्निधानपात्राः इति कृत्वा शिशुषु अपि भगवन्तं पश्यति। अतः अयं समदृक्। अपि च समदृक् नाम सुखदुःखयोः समः। यदा वृष्टिः आयाति तदा छत्रं स्वीकृत्य न गच्छति सः। वृष्टिमध्ये यथा आतपः वर्तते तथा आतपे यथा गच्छति वृष्टिकालेपि तथैव गच्छति। तस्य वृष्टिकालः, आतपकालः, एवं शैत्यकालः इति काले विषमत्वमेव नास्ति, सर्वत्र समत्वं। यतः शरीरे तस्य अभिमानं नास्ति, अभिमानः नास्ति। शरीरे यस्य अभिमानः अस्ति तस्य खलु इदानीम् उष्णकालः, अतः मया तत्र फैन् अपेक्षितम् अथवा अस्माकं व्यजनम् अपेक्षितम् इति भावः भवति। यदा तु तस्य शरीरे अभिमानः भवति तदा तस्य शैत्यकालः, अतः कम्बलं शैत्यस्य रक्षणाय अपेक्षितम् इति भावः भवति। यदा तु तस्य शरीरे अभिमानः नास्ति, अभिमानः नास्ति, तदा सः किमपि नेच्छति। अतः अयं समदृक् निर्विकल्पकः। निर्विकल्पकः नाम इदं मदीयम् इदं तदीयम् इति विकल्प एव तस्य नास्ति। अस्मासु अस्ति खलु, मम पुस्तकं कोऽपि नयति चेत् मदीयं पुस्तकं किमर्थं नयसि इति पृच्छामि अहं। मम वस्त्रं कश्चन नयति चेत् मम वस्त्रं तत् किमर्थं त्वं स्वीकरोषि इति पृच्छामि। कुतः? तत् तदीयम् इदं मदीयम् इति अस्मासु भावः अस्ति। एषः तथा नास्ति। यदि मम पुरतः किञ्चित् पात्रे अन्नं स्थापितम्, अहं भोजनाय प्रवृत्तः, सः आगत्य किञ्चित् अन्नं स्वयं स्वीकृत्य भक्षयति, तस्य इदं तदीयमिति ज्ञानमेव नास्ति। प्रपञ्चे यद्यदस्ति तत्सर्वं भगवतः अधीनं, भगवद्व्यतिरिक्तः को वा अत्र स्वतन्त्रः अस्ति इत्येवं सर्वं भगवदधीनम् इति चिन्तयन् सर्वस्मिन् सत्तां जानाति, सर्वस्मिन् सत्तां नास्वत्ता नास्ति इत्यपि जानाति। एतादृशः सः निर्विकल्पकः इत्युच्यते। निर्विकल्पको नाम मदीयं तदीयम् इति भेदम् अपहाय सर्वम् ईश्वराधीनम् इति विज्ञाय यः स्थितवान् सः निर्विकल्पकः। एवम् एकान्तगतिः। एकान्तगतिः नाम अनेकेषां मध्ये न गच्छति, एकः एव गच्छति। एकान्तरतिः इति पाठान्तरमस्ति। एकान्तरतिनुन्निद्रः इति। एकान्तरतिः नाम कोऽर्थः? अनेकेषां मध्ये आनन्दः तस्य नास्ति, एकः एव निर्जने प्रदेशे विजनस्थले तिष्ठन् भगवन्तं चिन्तयित्वा आनन्दम् अनुभवति। सच्चिदानन्द अनुभवः तेन अनुभूयते। अन्यः तस्य लौकिकवस्तु भक्षणेन वा, लौकिकवस्तुदर्शनेन वा, लौकिकवस्तुस्पर्शनेन वा, लौकिकगीतादिश्रवणेन वा तस्य आनन्दो नास्ति। सः अन्तरेव भगवन्तं पश्यन्, भगवन्तं स्पृशन्, भगवन्तं जिघ्रन् आनन्दम् अनुभवति। सः एकान्तगतिः। एकान्तगतिः। एकान्तो नाम विजनस्थलं, तत्रैव गतिः, रतिः, आनन्दः यस्य अस्ति तादृशः। अपि च उन्निद्रः। उन्निद्रः नाम निद्रां त्यक्तवान् इति केचन व्याख्यां कुर्वन्ति। उद्गता निद्रा यस्य सः, यस्मात् सः उन्निद्रः नाम निद्रारहितः। तस्य अत्र प्रयोजनं नास्ति। कथं वा शुकः वेदव्यासस्य सन्निधौ भागवतं शुश्राव, एतादृशः खलु। उन्निद्रः चेत् भागवतं शुश्राव श्रोतुम् अवकाशः अधिकः अस्ति। अतः उन्निद्रः इत्यस्य निद्रारहितः इत्यर्थः अत्र न विवक्षितः। किन्तु उन्निद्रशब्दस्य अन्येषु पुराणेषु अर्थः उक्तः। किमिति? साम्यम् ईश्वररूपेषु सर्वत्र तदधीनतां पश्यति ज्ञानसम्पत्त्या उन्निद्रो यस्य योगवित्। सः तादृशः योगज्ञः उन्निद्रः अथवा विनिद्रः इति उच्यते। कीदृशः? सर्वत्र विद्यमानेषु भगवतः रूपेषु साम्यं यः पश्यति, सर्वं भगवतः अधीनम् इति यः पश्यति, तादृशः विनिद्रः इति निरूप्यते।
नाम उन्निद्रः नाम इदानीं वयं सर्वे वस्तुतः निद्रालवः स्मः। कुत इति चेत् अस्माकं यथार्थज्ञानं नास्ति। यत्र यथार्थज्ञानं नास्ति तत्र निद्रा इति शब्दः प्रयुज्यते। कृष्णः गीतायां वक्ति ययेष सुप्तेषु जागर्ति कामं कामं पुरुषो निर्मिमाणः इति उपनिषदः अर्थम् आदाय सः वदति ययेषु सुप्तेषु। इदानीं एते सर्वेपि यत्र निद्रान्ति तत्र योगी जागृतावस्थां प्राप्नोति। यत्र योगी जागर्ति तत्र एते सर्वेपि निद्रान्ति इति कृष्णः गीतायां वक्ति। नाम योगी तावत् भगवद्विषये जागरूकः वर्तते। तद्विषये एते सर्वेपि निद्रालवः सन्ति। ये अयोगिनः यत्र जागृति नाम यत्र सः ज्ञानी जागृति तत्र भूतानि सर्वाण्यपि निद्रान्ति। यत्र तु इमानि भूतानि नाम अस्मत्सदृशानि यत्र जागरन्ति अजागृति अर्थात् अत्र जागृतावस्था अस्ति लौकिकविषयेषु तत्र योगिनः निद्रान्ति। तद्विषये ते तु चिन्तनमेव न कुर्वन्ति। अतः उन्निद्रः नाम निद्रां त्यक्तवान्। कुत्र? भगवद्विषये निद्रां त्यक्तवान्। भगवज्ञानी अपरोक्षज्ञानी इत्यर्थः। ये अपरोक्षं ज्ञानं प्राप्तवन्तः ते तु गूढाः मूढाः इति मूढ इव सः ईयते। गूढः नाम कोऽर्थः? अन्तः ज्ञानमस्ति बाह्यं न प्रदर्शयति सः गूढः। अयम् अन्तर्ज्ञः वर्तते बाह्यं तादृशज्ञानं न प्रदर्शयति खलु, अतः अयं गूढः। मूढः इव नाम मूढः नाम किमपि न जानाति, वाक्यमपि किमपि न जानाति, तद्वत् एषः सर्वत्र चलति। तथा च गूढ इव मूढ इव ईयते ज्ञायते तादृशः भवति वेदव्यासस्य पुत्रः शुकः। तादृशः शुकः कथं वा वेदव्यासस्य सन्निधौ श्रीमद्भागवतीं कथां शुश्राव, कथम् आलक्षितपौरैः। इदानीं भवता उक्तं किमिति, परीक्षित राजा परीक्षित गंगायाः तीरे आगच्छत्। तत्र पौराः सर्वे आसन्। तत्र शुकः आगच्छत् भागवतीं कथाम् अवदत्। परन्तु अयं शुकः इति पौरैः कथम् आलक्षितः ज्ञातः। सम्प्राप्तः कुरुजाङ्गलं, कुरुजाङ्गले खलु वर्तते अस्माकं राजा परीक्षित। तत्र कुरुजाङ्गलं प्रति कथमयं सम्प्राप्तः। उन्मत्त मूक जडव विचरन् गजसाह्वये। अयम् उन्मत्तवत् मूकवत् जडवत्, जडवत् नाम मूढः, मूढवत् विचरन् सर्वत्र संचरन् गजसाह्वये। गजसाह्वयो नाम हस्तिनापुरम्। गजो नाम हस्ति, गज इति आह्वयेन सहितः प्रदेशः गजसाह्वयः। आह्वयो नाम हस्ति इति नाम यस्य पुरस्य अस्ति सः गजसाह्वयः नाम हस्तिनपुरः, हस्तिनपुरम्। तत्र हस्तिनापुरे अथवा हस्तिनापुरे विचरन् संचरन् कथमिव संचरन्, उन्मत्तवत् मूकवत् जडवच्च संचरन् अयं कुरुजाङ्गलं प्राप्तः सन् कथं वा पौरैः आलक्षितः। अयमेव शुकाचार्यः इति पौराः कथं ज्ञातवन्तः इति प्रश्न, पंचमं प्रश्नम् एषः अपृच्छत्। षष्ठः प्रश्नः श्वः अस्माभिः दृश्यते। इदानीं श्वः पाठः भविष्यति, दशमी अस्ति। परश्वः आरभ्य अस्माकमत्र काचन परीक्षा चलति छात्रान् एकादशी आरभ्य। अतः एकादशीम् आरभ्य दिवसचतुष्टयपर्यन्तम् अनध्ययनेषु पाठो न भविष्यति। पुनः द्वितीयायां परिपाठः भविष्यति, परन्तु श्वः पाठः भविष्यति। नमस्कारः। धन्यवादः, धन्यवादः। То есть завтра будет, а потом уже до 9 не будет, да? Потому что меня не было. Ага. Завтра будет, потом до 9 не будет. Окей, хорошо. Спасибо.
भवतु। हरे